ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुहादिप्रकरणं पठन्तः स्मः। भुहादिप्रकरणस्यास्य अस्माकं क्रमे तत्र 91तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 91तमे पाठे तत्र सर्वादौ तावत् सनाद्यन्ताधातवः इति तत्र सूत्रम् अस्माभिः पठितम्। सनादयः कमेर्ण्यन्ताः प्रत्ययाः अन्ते येषां ते धातुसंज्ञाः स्युः इत्युक्तम्। ततश्च धातुत्वात् लडादयः नाम आय इति स्वार्थे यः प्रत्ययः विहितः गुप् इति धातोः सोऽपि सनादिः अतः सनाद्यन्तत्वात् धातुसंज्ञा भवति। धातुत्वात् तत्र लटि तिपि शपि तत्र पररूपे च सति गोपायति इति रूपं भवति इति तत्र अस्माभिः पठितं। लटः सर्वाणि रूपाणि दृष्टानि। लिटि तु कश्चन विशेषः दृष्टः। तत्र आयादेशविकल्पार्थं लिटि तत्र अस्माभिः आयादय आर्धधातुके वा इति सूत्रं पठितं। तत्र आर्धधातुकविवक्षायाम् आयादयो वा स्युः इति अर्थः तत्र दृष्टः। तदनन्तरम् आं प्रत्ययः अत्रापि भवतु तदर्थं तत्र सूत्रमुक्तं कास् प्रत्ययादाममन्त्रे लिटि। कास् धातोः प्रत्ययान्तेभ्यश्च आं स्यात् लिटि न तु मन्त्रे इति तस्य अर्थः दृष्टः। किञ्च तत्र वार्तिकमपि उक्तं कास्यनेकाजग्रहणं कर्तव्यम् इति। तत्र तस्य वार्तिकस्य अर्थः उक्तः। सूत्रे प्रत्ययग्रहणम् अपनीय तत्स्थाने अनेकाचः इति वाच्यमित्यर्थः। अतः कास्यनेकाचः आं वक्तव्यः लिटि इति आहत्य सूत्रस्य अर्थः वार्तिकसहितः अर्थः अत्र ज्ञेयः भवति। समीचीनं। ततः गोपाय आम् इत्यवस्थायां नाम आमः अनुप्रयोगः यदा जातः तदा गोपाय आम् इत्यवस्थायाम् अतो लोपः इत्यनेन सूत्रेण गोपाय इत्यत्र यकारोत्तरवर्तिनः अकारस्य लोपः वक्तव्यः इति कृत्वा तत्र आदौ तु आर्धधातुके इति अधिकारः आरब्धः। ततः अतो लोपः इत्यनेन सूत्रेण तत्र अकारलोपविधानम् उक्तं। तत्र उक्तं यत् आर्धधातुकोपदेशकाले यदकारान्तम् अर्थात् यत् अकारान्तं तस्य अकारस्य लोपः स्यात् आर्धधातुके परे। ततः गोपायाञ्चकार गोपायां बभूव गोपायामास इत्यादीनि रूपाणि साधितानि। आयः प्रयोगाभावे जुगोप जुगुपुतुः जुगुपुः इत्यादीनि रूपाणि अपि दृष्टानि। ततश्च अयं धातुः वेट् भवति ऊदित्वा स्वरति सूति सूयति धूयोदितो वा इत्यनेन। अतः तत्र वलादावार्धधातुके परतः विकल्पेन जुगोपिथ जुगोप्थ गोपयिता गोपिता गोप्ता इत्यादीनि रूपाणि अपि तत्र दृष्टानि। लिटि अपि रूपवैविध्यं नाम आयादेशाभावपक्षे अपि रूपवैविध्यं वसि मसि अपि रूपवैविध्यम् अपि च लुटि अपि रूपवैविध्यं तत्र दृष्टं। लुटि त्रिविधानि रूपाणि गोपयिता इति आयपक्षे तदभावपक्षे पुनः इड्विकल्पः अतः गोपिता गोप्ता इति इमानि सर्वाणि अपि रूपाणि तत्र दृष्टानि।
इति एतावान् विषयः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। गोपायितेति लुटि आयप्रत्ययपक्षे नित्यमिट्, आयप्रत्ययाभावपक्षे इड्विकल्पः। ऊदित्वस्य केवले चरितार्थत्वात् तदाह गोपिता गोप्तेति गोपायिष्यति गोपिष्यति गोप्स्यति गोपायतु अगोपायत् गोपायेत्। ततः उक्तवान् व्याख्याता आशीर्लिङ्गे आयप्रत्ययपक्षे अतो लोपे रूपमाः गोपाय्यात् इति। गोपाय्यात् इत्यतः अग्रे अस्माभिः पठनीयं वर्तते। एतावान् विषयः गते पाठे पठितः। अयञ्च 91तमः पाठः सम्पन्नः इत्युक्तमेव। अधुना तावत् भ्वादिप्रकरणस्यास्य 92तमः पाठः अथवा 92तमः पाठः अथवा 90तमः इत्येव शुद्धप्रयोगः। 92तमः नैव अत्र विकल्पेन भवति तमट्, अतः 92तः पाठः इत्यपि वक्तुं शक्यते। तद्धितेषु पठिष्यते विस्तरेण। किं कथयति? गोपाय्यादिति कथयति आयप्रत्ययाभावे आह। आदौ गोपाय्यात् इत्यत्र रूपाणि ह्यः अपि उक्तानि, सकृत् पुनः वदामि। गोपाय्यात् गोपाय्यास्तां गोपाय्यासुः, एवं खलु? गोपाय्याः गोपाय्यास्तं गोपाय्यास्त गोपाय्यासं गोपाय्यास्व गोपाय्यास्म, इमानि रूपाणि भवन्ति। ततः तदेव व्याख्याता कथयति आयप्रत्ययाभावे आह। नाम आयप्रत्ययः आयादय आर्धधातुकपरतः विकल्पेन इत्युक्तं खलु। अतः तदा चेत् गुप्यात् गुप्यास्तां गुप्यासु गुप्याः गुप्यास्तं गुप्यास्त गुप्यासं गुप्यास्व गुप्यास्म एवं कथयति। लुङि सिचि आयप्रत्यये पक्षे, नाम सिचि परतः सिचः आर्धधातुकत्वं भवति खलु। अतः आयस्य विकल्पः भवति। अतः कथयति आयप्रत्ययपक्षे आह अगोपायीत् इति मूले उक्तं खलु। अगोपायीत् तर्हि कथं रूपाणि भविष्यन्ति आयप्रत्ययपक्षे? अगोपायीत् अगोपायिष्टाम् अगोपायिषुः अगोपायीः अगोपायिष्टम् अगोपायिष्ट अगोपायिषम् अगोपायिष्व अगोपायिष्म। सम्यक्। ततः अग्रे कथयति गुप्यात्। नैव एतत्तु जातं खलु, लुङि वर्तामहे वयम्। अग्रे कथयति आयप्रत्ययाभावे इति रूपमाः अगोपीत् इति। अतः इटः पक्षे तत्र इट् विकल्पः खलु। अतः इटः पक्षे अगोपीत् अगोपिष्टाम् अगोपिषुः अगोपीः अगोपिष्टम् अगोपिष्ट अगोपिषम् अगोपिष्व अगोपिष्म। अगोपीत् इत्यत्र कथयति ईट् इति सिज्लोपः, तत्तु अस्माभिः पूर्वं पठितमेव। अग्रे च कथयति नेट् इति हलन्तलक्षणवृद्धेर्निषेधः। नाम अत्र वदव्रजहलन्तस्य आचः इत्यनेन वृद्धिः प्राप्ता भवति, परन्तु तस्याः हलन्तलक्षणवृद्धेः निषेधः अत्र क्रियते इति भावः। ततः कथयति इडभावे तु इटः परत्वाभावात् नसिज्लोपः इति। एवं खलु। इडभावः यस्मिन् पक्षे, नाम यस्मिन् पक्षे इडागमः न भवति, स्वर्ति सूति इत्यादि सूत्रविकल्पद्वारा, तदा तु नाम इडभावे तु इटः परत्वाभावात्, नाम इटः परकत्वाभावात् नसिज् लोपः, सिज् लोपः न भवति इति भावः। ईटि इत्यस्य प्रवृत्तिर्न भवति इति भावः। एवं खलु। अतः कथं रूपाणि भवन्ति? अगौप्सीत् इति कथयति व्याख्याता वदव्रज इति वृद्धिः। नाम सेट् परकत्वम् इट् परतः न लभ्यते, नाम सेट् परकत्वं नास्ति सिचः इति कृत्वा वदव्रजहलन्तस्य आचः इत्यस्य निषेधः अपि न प्रवर्तते नेटि इत्यनेन, यतो हि इट् नास्ति अत्र, निषेधः न प्रवर्तते इति कृत्वा वृद्धिः भवत्येव। गो स्थाने ओ इत्यस्य स्थाने औ इति आगच्छति इति भावः। अतः अगौप्सीत् अगौप्सिष्टाम् अगौप्सिषुः अगौप्सीः अगौप्सिष्टम् अगौप्सिष्ट अगौप्सिषम् अगौप्सिष्व अगौप्सिष्म एवं रूपाणि अत्र भवन्ति। नैव
इट् न भवति खलु। अतः पुनः वदामि, अगौप्सीत् अगौप्ताम् इति। यतः इटः तु प्रसङ्गः एव नास्ति। इट् नास्ति चेत् द्विवचने अगौप्सीत् अगौप्सीत् अगौप्ताम् अगौप्सुः नैव अगौप्सीत् एवं द्विवचने सिच् भवति, तस्य झलो झलि इत्यनेन लोपः भवति खलु, तदपि स्मर्तव्यं खलु। अगौप्सुः अगौप्सीः अगौप्स्तम् अगौप्तम् अगौप्त अगौप्सम् अगौप्स्व अगौप्स्म एवं रीत्या अत्र रूपाणि अस्माभिः अवगन्तव्यानि। सम्यक्। इति इडभावपक्षे रूपाणि। अग्रे व्याख्याता कथयति, अगोपायिष्यत् अगोपिष्यत् नाम अगोपायिष्यत् अगोपिष्यत् अगोप्स्यत् इति त्रिविधानि रूपाणि। नाम तत्र आयप्रत्ययपक्षे अगोपायिष्यत् अगोपायिष्यताम् अगोपायिष्यन् अगोपायिष्यः अगोपायिष्यतम् अगोपायिष्यत अगोपायिष्यम् अगोपायिष्याव अगोपायिष्याम एवं रूपाणि। आयप्रत्ययाभावपक्षे तत्रापि इटः पक्षे स्वरतिसूतिधुन्योदितो वा इत्यनेन तत्र व्याख्यात्रायकं रूपमग्रे प्रदत्तं वर्तते। अगोपिष्यत् अन्यानि अस्माभिः रूपाणि वक्तव्यानि। इटः पक्षे अगोपिष्यत् अगोपिष्यताम् अगोपिष्यन् अगोपिष्यः अगोपिष्यतम् अगोपिष्यत अगोपिष्यम् अगोपिष्याव अगोपिष्याम। इडभावपक्षे अगोप्स्यत् अगोप्स्यताम् अगोप्स्यन् अगोप्स्यः अगोप्स्यतम् अगोप्स्यत अगोप्स्यम् अगोप्स्याव अगोप्स्याम इति इमानि रूपाणि अत्र भवन्ति। इत्यस्ति कश्चन विशेषः। अस्तु, इदानीम् अग्रे धातुः वर्तते धूप। गुपूधूपविच्छिपणिपणिभ्यायः इति खलु तत्र पठितम्। अतः अग्रिमः धातुः अत्र धूप इति अस्ति। सूत्रेपि अग्रिमः धातुः धूप इत्येव पठितं वर्तते। सन्तापे सन्तापार्थकः अयं धातुः वर्तते। कथयति व्याख्यात मूले तत्र धूपायति इति एकं रूपम्, अन्यानि च कानिचन रूपाणि अग्रे लिटः लुटः च प्रदत्तानि वर्तन्ते। अस्तु, व्याख्याता कथयति धूपसन्ताप इति गुपूधुप् इति आयः आर्धधातुके तत् विकल्पः इति। आम्, तर्हि प्रकृते आम् आय इति प्रत्ययः भवति धूप आय। अत्र ह्रस्वोपधः लघुपदत्वं नास्ति इति कृत्वा लघुपदगुणोऽपि न भवति। अतः धूपायति धूपायतः धूपायन्ति धूपायसि धूपायथः धूपायथ धूपायामि धूपायाव धूपायावः धूपायामः इत्येवं लटिरूपाणि अत्र भवन्ति। सम्यक्। तदनन्तरं लिटि, तद् आमः अनुप्रयोगपक्षे कास्यनेकाचः कास् प्रत्ययादामन्त्रे लिटि अर्थात् कास्यनेकाचः आम् वक्तव्यो लिटि इति वार्तिकसहितः यः अर्थः अस्माभिः ज्ञातः। तदनुसारम् आमि परतः आयादेशपक्षे अनेकास्त्वं भवति खलु। अतः धूपायाञ्चकार धूपायाञ्चक्रतुः धूपायाञ्चक्रुः धूपायाञ्चकर्थ धूपायाञ्चक्रतुः धूपायाञ्चक्र धूपायाञ्चकार धूपायाञ्चकर धूपायाञ्चक्रुव धूपायाञ्चक्रुम। सम्यक्। भूधातोः अनुप्रयोगे धूपायां बभूव धूपायां बभूवतुः धूपायां बभूवुः धूपायां बभूविथ धूपायां बभूवथुः धूपायां बभूव धूपायां बभूव धूपायां बभूविव धूपायां बभूविम। तदनन्तरम् अस् धातोः अनुप्रयोगे धूपायामास धूपायामासतुः धूपायामासुः धूपायामास एवं धूपायामासितः धूपायामासथुः धूपायामास धूपायामास धूपायामासिव धूपायामासिम इति इमानि रूपाणि अत्र भवन्ति। आयप्रत्ययपक्षे तदभावपक्षे तु अत्र एकं रूपं मूले प्रदत्तं वर्तते दुधूप
नाम धूप धूप धू धूप अभ्यासे चर्चा एवं खलु दु दु दू धूप ह्रस्वः दु धूप दुधूप दुधूपः दुधूपतुः दुधूपुः दुधूपिथ दुधूपथुः दुधूप दुधूप दुधूपिब दुधूपिम एवं खलु एवम् अत्र रूपाणि भवन्ति सम्यक्। ततः अग्रे लुट् लकारः भवति खलु तस्य रूपं मूले आयादेशपक्षे प्रदत्तं वर्तते किं धूपायितासि धूपायितासि इति प्रदत्तं वर्तते खलु परन्तु वयं सर्वाणि रूपाणि वदामः प्रथमपुरुषस्य आदौ वदामः धूपायिता धूपायितारौ धूपायितारः धूपायितासि धूपायितास्तः धूपायितास्थ धूपायितास्मि धूपायितास्वः धूपायितास्मः एवं लुटि तत्र आयाभावपक्षे कथं रूपाणि धूपितासि एवं खलु धूपितासि धूपितास्थः धूपितास्थ धूपितास्मि धूपितास्वः धूपितास्म धूपितास्थः मध्यमपुरुषे कथं धूपितास्थः धूपितास् कथं पुनः वदामि धूपिता धूपितारो धूपितारः धूपितासि धूपितास्थ धूपितास्थ धूपितास्मि धूपितास्वः धूपितास्मः सम्यक् इति अत्र इडविकल्पः तु नास्ति यतोहि अयं धातुः उदित् नास्ति अतः सम्यक् अस्तु अतः इट् भविष्यत्येव इति भावः। तदनन्तरं लृट् अपि रूपद्वयम् आयपक्षे एकं रूपं तदभावपक्षे च अपरं रूपम् अतः तत्र आयपक्षे धूपायिष्यति धूपायिष्यतः धूपायिष्यन्ति धूपायिष्यसि धूपायिष्यथः धूपायिष्यथः धूपायिष्यामि धूपायिष्यावः धूपायिष्यामः तदभावपक्षे धूपिष्यति धूपिष्यतः धूपिष्यन्ति धूपिष्यसि धूपिष्यथः धूपिष्यथः धूपिष्यामि धूपिष्यावः धूपिष्यामः। तदनन्तरं लोट् धूपायतु धूपायतात् धूपायतां धूपायन्तु धूपाय धूपायतात् धूपायतं धूपायत धूपायानि धूपायाव धूपायाम। तदनन्तरं लङ् अधूपायत् अधूपायताम् अधूपायन् अधूपायः अधूपायतम् अधूपायत अधूपायम् अधूपायाव अधूपायाम। तदनन्तरं लिङ् धूपाये धूपायेतां धूपायेयुः धूपायेः धूपायेतं धूपायेत धूपायेम धूपायेव धूपायेम। आशीर्लिङ्गी अपि तदेव आर्धधातुकपरत्वं भवति इति कृत्वा आयादेशः भवति एकस्मिन् पक्षे अपरस्मिन् पक्षे आयादेशः न भवति। अतः आयादेशपक्षे धूपाय्या धूपाय्यास्तां धूपाय्यासु धूपाय्याः धूपाय्यास्तं धूपाय्यास्त धूपाय्याः धूपाय्यास्तं धूपाय्यासं धूपाय्यास्व धूपाय्यास्म। तदनन्तरं तदेव आयादेशाभावपक्षे धूप्या धूप्यास्तां धूप्यासु धूप्याः धूप्यास्तं धूप्यास्त धूप्यासं धूप्यास्व धूप्यास्म सम्यक्। तदनन्तरं तत्र लुङ्लकारः वर्तते अत्रापि विकल्पेन आयादेशः। अतः आयादेशपक्षे रूपं तत्र भवति अधूपायीत् अधूपायिष्टाम् अधूपायिषुः अधूपायीः अधूपायिष्टा अधूपा पुनः वदामि अधूपायीत अधूपायिष्टाम् अधूपायिषुः अधूपायीः अधूपायिष्टाम् अधूपायिषुः अधूपायिषम् अधूपायिष्व अधूपायिष्म। आयादेशभावपक्षे अधूपीत् अधूपिष्टाम् अधूपिषुः अधूपीः अधूपिष्टम् अधूपिष्ट अधूपिषम् अधूपिष्व अधूपिष्म इति अस्ति। तदनन्तरं लृङ् लकारः तत्रापि रूपद्वयम् आयप्रत्ययपक्षे एकं रूपं कथम् अधूपायिष्यत् अधूपायिष्यताम् अधूपायिष्यन् अधूपायिष्यः अधूपायिष्यतम् अधूपायिष्यत अधूपायिष्यम् अधूपायिष्याव अधूपायिष्याम सम्यक्। तदनन्तरं तत्र अग्रे भवति आयाभावपक्षरूपम् अधूपिष्यत् अधूपिष्यताम् अधूपिष्यन् अधूपिष्यः अधूपिष्यतम् अधूपिष्यत अधूपिष्यम् अधूपिष्याव अधूपिष्याम
एवं धूपधातोः अपि इमानि रूपाणि अस्माभिः बुद्धौ स्थापनीयानि। ततः व्याख्याता किं कथयति? नैव, व्याख्याता तु अग्रे एव धातोः चिन्तनं कुर्वन् अस्ति। मूले तत्र धातुः उक्तः अस्ति अग्रे, जप जल्प व्यक्तायां वाचि इति अस्ति अग्रिमं धातुद्वयम्। जपमानसे च इत्यपि कथयति। तर्हि जपधातोः रूपाणि अत्र आदौ वदामः। तत्र जपति जपतः जपन्ति जपसि जपतः जपतः जपामि जपावः जपामः। तदनन्तरं लिट् एत्वाभ्यासलोपौ भविष्यतः तत्र तत्र निमित्तेषु सत्सु। अतः जजाप जेपतुः जेपुः जेपिथ जेपथुः जेप जे जजाप जजप जेपिव जेपिम। सम्यक्। तदनन्तरं लुट् जपिता जपितारो जपितारः जपितासि जपितास्थः जपितास्थ जपितास्मि जपितास्वः जपितास्मः। ततः लृट् जपिष्यति जपिष्यतः जपिष्यन्ति जपिष्यसि जपिष्यथः जपिष्यथः जपिष्यामि जपिष्यावः जपिष्यामः। तदनन्तरं लोट् जपतु जपतात् जपतां जपन्तु जप जपतात् जपतं जपत जपानि जपाव जपाम। लङ् अजपत् अजपताम् अजपन् अजपः अजपतम् अजपत अजपम् अजपाव अजपाम। ततः लिङ् जपेत् जपेतां जपेयुः जपेह जपेतं जपेत जपेयं जपेव जमेम जपेम। ततः आशीर्लिङ् जप्यात् जप्यास्तां जप्यासुः जप्याः जप्यास्तं जप्यास्त जप्यासं जप्यास्व जप्यास्म। ततः लुङ् वृद्धिविकल्पः स्मर्तव्यः अतो हलादेर्लघोः। अतः अजापीत् अजपीत् अजापिष्टाम् अजपिष्टाम् अजापिषुः अजपिषुः अजापीः अजपीः अजापिष्टम् अजपिष्टम् अजापिष्ट अजपिष्ट अजापिषम् अजपिषम् अजापिष्व अजपिष्व अजापिष्म अजपिष्म। ततः लृङ् अजपिष्यत् अजपिष्यताम् अजपिष्यन् अजपिष्यः अजपिष्यतम् अजपिष्यत अजपिष्यम् अजपिष्याव अजपिष्याम। एवं रूपाणि। अग्रे जल्प इति वर्तते। तत्र जल्पति जल्पतः जल्पन्ति जल्पति जल्पतः जल्पतः जल्पामि जल्पावः जल्पामः। ततश्च लिट् जजल्प जजल्पतुः जजल्पुः जजल्पिथ जजल्पथुः जजल्प जजल्प जजल्पिव जजल्पिम। ये तो अभ्यासलोपप्रसङ्गः नास्ति। अस्तु। लुट् जल्पिता जल्पितारो जल्पितारः जल्पितासि जल्पितास्थः जल्पितास्थ जल्पितास्मि जल्पितास्वः जल्पितास्मः। लृट् जल्पिष्यति जल्पिष्यतः जल्पिष्यन्ति जल्पिष्यसि जल्पिष्यथः जल्पिष्यथः जल्पिष्यामि जल्पिष्यावः जल्पिष्यामः। लोट् जल्पतु जल्पतात् जल्पतां जल्पन्तु जल्पजल्पतात् जल्पतं जल्पत जल्पानि जल्पाव जल्पामः। लङ् अजल्पत् अजल्पताम् अजल्पन् अजल्पः अजल्पतम् अजल्पत अजल्पम् अजल्पाव अजल्पाम। ततः विधिलिङ्लकारः जल्पेत् जल्पेतां जल्पेयुः जल्पेः जल्पितं जल्पेत जल्पेयं जल्पेव जल्पेम। आशीर्लिङ्लकारः जल्प्यात् जल्प्यास्तां जल्प्यासुः जल्प्याः जल्प्यास्तं जल्प्यास्त जल्प्यासं जल्प्यास्व जल्प्यास्म। लुङ् अजल्पीत् अजल्पिष्टाम् अजल्पिषुः अजल्पीः अजल्पिष्टम् अजल्पिष्ट अजल्पिषम् अजल्पिष्व अजल्पिष्म। लृङ् अजल्पिष्यत् अजल्पिष्यताम् अजल्पिष्यन् अजल्पिष्यः अजल्पिष्यतम् अजल्पिष्यत अजल्पिष्यम् अजल्पिष्याव अजल्पिष्याम। एवं जल्पधातोः रूपाणि। तत्र मानसे अर्थात् मानसे उच्चारणे अपि इदम् अयं जप इति धातुः भवति इति उक्तमेव। नाम अस्य रूपाणि उक्तानि एव, अर्थे भेदः तावदेव। अग्रे
चप धातुः वर्तते सान्त्वने इति। सान्त्वनार्थे, सान्त्वनादानार्थे अयं धातुः। कथं तर्हि रूपाणि? चपति चपतः चपन्ति चपसि चपथः चपथ चपामि चपावः चपामः। लिट् चचाप चेपतुः चेपुः चचाप नैव चेपिथ चेपतुः चेप चचाप चचप चेचिव चेचिम। अग्रे नैव नैव चचाप चचप चेपिव चेपिम एवं रीत्या। अस्तु अस्तु, न तु चेचिव चेचिम, चेपिव चेपिम चेपिव चेपिम इति। अस्तु। लुट् चपिता चपितारौ चपितारः चपितासि चपितास्थः चपितास्थ चपितास्मि चपितास्वः चपितास्मः। लृट् चपिष्यति चपिष्यतः चपिष्यन्ति चपिष्यसि चपिष्यतः चपिष्यतः चपिष्यामि चपिष्यावः चपिष्यामः। लोट् चपतु चपतात् चपतां चपन्तु चप चपतात् चपतं चपत चपानि चपाव चपाम। लङ् अचपत् अचपताम् अचपन् अचपः अचपतम् अचपत अचपम् अचपाव अचपाम। लिङ् चपेत् चपेतां चपेयुः चपेः चपेतं चपेत चपेयं चपेव चपेम। आश्रिलिङ् चप्यात् चप्यास्तां चप्यासुः चप्याः चप्यासं चप्यास चप्यासं चप्यास चप्यास्म। लुङ् अतोहरादेर्लघो इति स्मर्तव्यम्। अचापीत् अचपीत् अचापिष्टाम् अचपिष्टाम् अचापिषुः अचपिषुः अचापीः अचपीः अचापिष्टम् अचपिष्टम् अचापिष्ट अचपिष्ट अचापिषम् अचपिषम् अचापिष्व अचपिष्व अचापिष्म अचपिष्म। लृङ् अचपिष्यत् अचपिष्यताम् अचपिष्यन् अचपिष्यः अचपिष्यतम् अचपिष्यत अचपिष्यम् अचपिष्याव अचपिष्याम। ततः अग्रे वर्तते शप समवाये समवायार्थकः धातुः। व्याख्याता कथयति शोपदेशोऽयम्, अयं शोपदेशः वर्तते। सम्यक्। तर्हि तद् धात्वादेशः सः इत्यनेन षकारस्य सकारः भवति इति भावः। तर्हि तत्र रूपाणि कथं? शपसमवाये, समवायविषये मूले किञ्चित् इतोपि कथयति। समवायः सम्बन्धः सम्यक् अवबोधः वा इति। सम्बन्धत्वस्य सम्बन्धत्वम् अथवा अवबोधः इत्यपि अर्थः भवति। तर्हि कथं रूपाणि? सपति सपतः सपन्ति सपसि सपथः सपथः सपामि सपावः सपामः। ततः अग्रे तत्र लिट् ससाप एवं खलु। ससाप सेपतुः सेपुः सेपिथः सेपथुः सेप से ससाप ससप सेपिव सेपिम। लुट् सपिता सपितारौ सपितारः सपितासि सपितास्थः सपितास्थ सपितास्मि सपितास्वः सपितास्मः। लृट् सपिष्यति सपिष्यतः सपिष्यन्ति सपिष्यसि सपिष्यथः सपिष्यथः सपिष्यामि सपिष्यावः सपिष्यामः। लोट् सपतु सपतात् सपतां सपन्तु सप सपतात् सपतं सपत सपानि सपाव सपाम। लङ् असपत् असपताम् असपन् असपः असपतम् असपत असपन् असपाव असपाम। लिङ् सपेत् सपेतां सपेयुः सपेः सपेतं सपेत सपेयं सपेव सपेम। आश्रिलिङ् सप्यात् सप्यास्तां सप्यासुः सप्याः सप्यास्तं सप्यास्त सप्यासं सप्यास्व सप्यास्म। लुङ् असापीत् तदेव अतोहरादेर्लघोः। असापीत् असपीत् असापिष्टाम् असपिष्टाम् असापिषुः असपिषुः असापीः असपीः असापिष्टम् असपिष्टम् असापिषुः नैव असापिष्ट असपिष्ट असापिषम् असपिषम् असापिष्व असपिष्व असापिष्म असपिष्म। तदनन्तरं अग्रे भवति लृङ् असपिष्यत् असपिष्यताम् असपिष्यन् असपिष्यः असपिष्यतम् असपिष्यत असपिष्यम् असपिष्याव असपिष्याम। एवं खलु। अग्रे कथयति मूले रपलपव्यक्तायां वाचि। तर्हि रप इत्यस्य रूपाणि वदामः। रपति रपतः रपन्ति रपसि रपतः रपथ रपामि रपावः रपामः।
ततश्च लिट् रराप रेपतुः रेपुः रेपिथ रेपथुः रेप रराप ररप रेपिव रेपिम लुट् रपिता रपितारो रपितारः रपितासि रपितास्थ रपितास्थ रपितास्मि रपितास्वः रपितास्मः लृट् रपिष्यति रपिष्यतः रपिष्यन्ति रपिष्यसि रपिष्यथः रपिष्यथः रपिष्यामि रपिष्यावः रपिष्यामः लोट् रपतु रपतात् रपतां रपन्तु रपरपतात् रपतं रपतरपानि रपावरपाम रपाणि अणत्वं भवेत् खलु लङ् अरपत् अरपताम् अरपन् अरपः अरपतम् अरपतः अरपम् अरपाव अरपाम लिङ् रपेत् रपेतां रपेयुः रपेः रपेतं रपेद रपेयं रपेव रपेम आशिलिङ् रप्यात् रप्यास्तां रप्यासुः रप्याः रप्यास्तं रप्यास रप्यासं रप्यास्व रप्यास्म लुङ् अरापीत् अरपीत् अरापिष्टाम् अरपिष्टाम् अरापिषुः अरपिषुः अरापिः अरपीः अरापिष्टम् अरपिष्टम् अरापिष्ट अरपिष्ट अरापिषम् अरपिष्म अरापिषम् अरपिषम् अरापिष्व अरपिष्व अरापिष्म अरपिष्म ततः लृङ् अरपिष्यत् अरपिष्यताम् अरपिष्यन् अरपिष्यः अरपिष्यतम् अरपिष्यत अरपिष्यम् अरपिष्याव अरपिष्याम सम्यक् तदनन्तरम् अग्रे वर्तते लप् एवं खलु लपति लपतः लपन्ति लपति लपतः लपथ लपां लपामि लपावः लपामः ततः लिट् ललाप लेपतुः लेपुः एत्वाभ्यासलोपो लेपिथ लेपथुः लेप ललाप ललप लेपिव लेपिम लुट् लपिता लपितारो लपितारः लपितासि लपितास्थ लपितास्थ लपितास्मि लपितास्वः लपितास्मः लृट् लपिष्यति लपिष्यतः लपिष्यन्ति लपिष्यसि लपिष्यथः लपिष्यथः लपिष्यामि लपिष्यावः लपिष्यामः लोट् लपतु लपतात् लपतां लपन्तु लपलपतात् लपतं लपत लपानि लपावलपाम लङ् अलपत् अलपताम् अलपन् अलपः अलपतम् अलपतः अलपम् अलपाव अलपाम विधिं लपेत् लपेतां लपेयुः लपेः लपेतं लपेद लपेयं लपेव लपेम आशिलिङ् लप्यात् लप्यास्तां लप्यासुः लप्याः लप्यास्तं लप्यास लप्यासं लप्यास्व लप्यास्म ततः लुङ् अलापीत् अलपित अलापिष्टाम् अलपिष्टाम् अलापिषुः अर्पिषुः अलापीः अलपीः अलापिष्टम् अलपिष्टम् अलापिष्ट अलपिष्ट अलापिषम् अलपिषम् अलापिष्व अलपिष्व अलापिष्म अलपिष्म लृङ् अलपिष्यत् अलपिष्यताम् अलपिष्यन् अलपिष्यः अलपिष्यतम् अलपिष्यत अलपिष्यम् अलपिष्याव अलपिष्याम अग्रे वर्तते चुपमन्दायामिति मूले कथ्यते चुपमन्दायां गतौ इति अग्रे व्याख्याता कथयति चवर्गप्रथमादिः अयं नाम चकारादिः चवर्गद्वितीयादिस्त्वनिट्कः छुप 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 इति वर्तते सः तु अनिट्कः सः प्रायः अग्रे आगच्छेत् कदाचित् भवतु चुप चुप् इत्यस्य रूपाणि वदामः मूले तस्य रूपत्रयम् उक्तमस्ति लटिचोपति लुटिचुचोप लिटिचुचोप लुटि चोपिता आदौ लिटः लटः वदामः आम् चोपति चोपतः चोपन्ति चोपसि चोपतः चोपथ चोपामि चोपावः चोपामः लिट् चुचोप चुचुपतुः चुचुपुः चुचोपिथ चुचुपथुः चुचुप चुचोप चुचुपिव चुचुमिम चुचुपिव चुचुपिम लुट् चोपिता चोपितारो चोपितारः चोपितासि चोपितास्थः चोपितास्थ चोपितास्मि चोपितास्वः चोपितास्मः लृट् चोपिष्यति चोपिष्यतः चोपिष्यन्ति चोपिष्यसि चोपिष्यथः चोपिष्यतः चोपिष्यामि चोपिष्यावः चोपिष्यामः ततः अग्रे भवति लङ् आम् अचोपत् अचोपताम् अचोपन् अचोपः अचोपतम् अचोपत अचोपम् अचोपाव अचोपाम लिङ् चोपेत् चोपेतां चोपेयुः चोपेः चोपेतं चोपेत चोपेयं चोपेव चोपेम आशिलिङ् चुप्यात् चुप्यास्तां चुप्यासुः चुप्याः चुप्यासं चुप्यास चुप्यासं चुप्यासो चुप्यास्म लुङ् अचोपीत् अचोपिष्टाम् अचोपिषुः अचोपीः अचोपिष्टम् अचोपिष्ट अचोपिषम् अचोपिष्व अचोपिष्म लृङ् अचोपिष्यत् अचोपिष्यताम् अचोपिष्यन् अचोपिष्यः अचोपिष्यतम् अचोपिष्यत अचोपिष्यम् अचोपिष्यम् अचोपिष्याव अचोपिष्याम सम्यक् अग्रे किं कथयति इति चेत् तुपतुम्प त्रुपतृम्प तुफतुम्प त्रुफतृम्फ हिंसार्थाः
व्याख्याता कथयति अष्टौ अपि उदुपधाः नाम उकारः उपधायां वर्तते तृतीयचतुर्थौ सप्तमाष्टमौ च रेफवान्तः रेफवान्तौ इति वक्तव्यं लेखनदोषः स्यात् वा इति रेफवान्तौ इति मूले स्पष्टी भविष्यति अस्तु तत्र मूले किमुक्तं तोपति तुतोप तुम्पति तुतुम्प तुतुम्पतुः इत्यादीनि क्रमशः रूपाणि उक्तानि वर्तन्ते क्रमशः वयम् एकमेकं धातुं स्वीकृत्य रूपाणि वदामः आदौ वर्तते धातुः तुप तुप इत्यस्य एकं रूपं मूले प्रदत्तं वर्तते तोपति एते सर्वेपि हिंसार्थकाः वर्तन्ते इत्युक्तमेव आं तर्हि प्रकृते कथं रूपाणि इति चेत् आम् तत्र तोपति तोपतः तोपन्ति तोपसि तोपतः तोपथ तोपामि तोपावः तोपामः लुट् नैव लिट् लिटः अपि एकं रूपं मूले प्रदत्तं तुतोप अतः तुतोप तुतुपतुः तुतुपुः तुतोपितः तुतुपुथुः तुतुप तुतोप तुतुपिव तुतुपिम लुट् तोपिता तोपितारो तोपितारः तोपितासि तोपितास्तः तोपितास्त तोपितास्मि तोपितास्वः तोपितास्मः लृट् तोपिष्यति तोपिष्यतः तोपिष्यन्ति तोपिष्यसि तोपिष्यतः तोपिष्यतः तोपिष्यामि तोपिष्यावः तोपिष्यामः लोट् तोपतु तोपतात् तोपतां तोपन्तु तोपतोपतात् तोपतं तोपत तोपानि तोपाव तोपाम लङ् अतोपत् अतोपताम् अतोपन् अतोपः अतोपतम् अतोपत अतोपम् अतोपाव अतोपाम विधिलिङ् तोपेत् तोपेतां तोपेयुः तोपेः तोपेतं तोपेत तोपेयं तोपेव तोपेम आशिलिङ् तुप्यात् तुप्यास्तां तुप्यासुः तुप्याः तुप्यास्तं तुप्यास्त अत्र गुणः न भवति यतोहि याचोटः कित्वं वर्तते तुप्याः तुप्यास्तं तुप्यास्त तुप्यासं तुप्यास्व तुप्यास्म लुङ् अतोपीत् अतोपिष्टाम् अतोपि अतोपिषुः अतोपिः अतोपिष्टम् अतोपिष्ट अतोपिषम् अतोपिष्व अतोपिष्म लृङ् अतोपिष्यत् अतोपिष्यताम् अतोपिष्यन् अतोपिषः अतोपिष्यतम् अतोपिष्यत अतोपिष्यम् अतोपिष्याव अतोपिष्याम सम्यक् अग्रे वर्तते तुम्प इत्यस्य खलु तस्य एकं लटः रूपं मूले प्रदत्तं तुम्पति कथं रूपाणि तुम्पति तुम्पतः तुम्पन्ति तुम्पसि तुम्पतः तुम्पतः तुम्पामि तुम्पावः तुम्पामः सम्यक् अपि सकर्मकाः इति वर्तन्ते सर्वेपि अस्तु अग्रे लिट् लिटः एकं रूपं मूले प्रदत्तं तुतुम्प तदनन्तरं तुतुम्पतुः तुतुम्पतुः इत्यत्र व्याख्याता कथयति तुतुम्पतुरित्यत्र नरोपमाशङ्क्य आहा संयोगादिति मूले पश्यन्तु संयोगात् परस्य लिटः कित्वा भावान् नलोपो न एवं खलु केन न लोपः अनिदितां हलोपधायाः ङिति अनिदित् वर्तते तुम्प इत्यत्र नकारात् लब्धः वर्तते पकारः मकारः अनुसारः भवति परसवर्णत्वं च भवति अतः संयोगात् परतः अत्र लिटः कित्वं न भवति असंयोगात् लिट्कित् इति उच्यते खलु न तु संयोगात् लिट्कित् अतः कित्वं नास्ति चेत् अनिदिताम् इत्यस्य कृते निमित्तं न लभ्यते निमित्तं न लभ्यते चेत् नकारस्य लोपोऽपि न भवति इति भावः सम्यक् अतः लिटि कथं रूपाणि तुतुम्पतुः इति नकारयुक्तानि रूपाणि नाम परसवर्णत्वेन अनुसारपरसवर्णत्वेन आगतः यः मकारः तद्युक्तानि रूपाणि एव इति भावः अतः तुतुम्प तुतुम्पतुः तुतुम्पुः तुतुम्पितः तुतुम्पथुः तुतुम्प तुतुम्प तुतुम्पिव तुतुम्पिम लुटि तुम्पिता तुम्पितारो तुम्पितारः तुम्पितासि तुम्पितास्तः तुम्पितास्त तुम्पितास्मि तुम्पितास्वः तुम्पितास्मः लृट् नैव लुटि रूपाणि उक्तानि खलु अधुना लृटि वदामः तुम्पिष्यति तुम्पिष्यतः तुम्पिष्यन्ति तुम्पिष्यसि तुम्पिष्यतः तुम्पिष्यतः तुम्पिष्यामि तुम्पिष्यावः तुम्पिष्यामः तदनन्तरं लोट् एवं खलु तुम्पत तुम्पतात् तुम्पतां तुम्पन्तु तुम्प तुम्पतात् तुम्पतात् तुम्पतं तुम्पता तुम्पानि तुम्पाव तुम्पाम लङ्
अतुम्पत् अतुम्पताम् अतुम्पन् अतुम्पः अतुम्पत अतुम्पतः अतुम्पः अतुम्पतम् अतुम्पत अतुम्पम् अतुम्पाव अतुम्पाम लिङ् तुम्पे तुम्पेतां तुम्पेयुः तुम्पेह तुम्पेतं तुम्पेता तुम्पेयं तुम्पेव तुम्पेम अग्रे कथयति आश्रिलिङ्गे मूले किदाशिषि इति कित्वान्नलोपः इति किदाशीति अत्र किदाशिषि इत्यनेन कित्वं भवति अतः नलोपः भवति व्याख्याता कथयति आशिलिङ्गे विशेषणाः किदाशिषि इति अस्तु तर्हि कथं रूपाणि अत्र नलोपे सति नलोपश्च अनिद्वान् हरोदायाः इति अतः कथं रूपाणि तुप्या तुप्यास्तां तुप्यासुः तुप्याः तुप्यास्तं तुप्यास्तुप्यासं तुप्यास्वतुप्यास्म इति ततः अग्रे तत्र अग्रे कश्चन विशेषः वर्तते परन्तु ततः पूर्वमादौ लुङि लृङि चापि रूपाणि वदामः अतुम्पीत् अतुम्पिष्टाम् अतुम्पिषुः अतुम्पीः अतुम्पिष्टाम् अतुम्पीः अतुम्पिष्टम् अतुम्पिष्ट अतुम्पिषम् अतुम्पिष्व अतुम्पिष्म ततः लृङ् अतुम्पिष्यत् अतुम्पिष्यताम् अतुम्पिष्यन् अतुम्पिष्यः अतुम्पिष्यतम् अतुम्पिष्यत अतुम्पिष्यम् अतुम्पिष्याव अतुम्पिष्याम सम्यक् ततः तत्र किमुक्तमिति चेत् व्याख्याता अग्रे इङ्गितं करोति प्रात्तुम्पतौ इति स्थिपानिर्देशोऽयं मूले उक्तं खलु प्रात्तुम्पतौ कविकर्तरी तत्र प्रात् इति पञ्चमी भवति तुम्पतौ इति सप्तमी भवति नाम तुम्पधातोः स्थिपानिर्देशः कृतः वर्तते तुम्पतौ इति ततः कथयति नाम अस्य वचनस्य अर्थं कथयति नाम पङ्क्तिः कथमस्ति प्रात् तुम्पतौ कविकर्तरि इति पारस्करादिगणे पाठात् सुट् इति व्याख्याता कथयति प्रात् तुम्पधातौ परे सुट् स्यात् कविकर्तरी सति इत्यर्थः नाम गौः यदा कर्ता भवति तदा सुडागमः भवति अतः प्रस्तुम्पति गौः इति रूपं भवति इति भावः पारस्करगणे एवं रीत्या पाठः क्रियते प्रात्तुम्पतौ कविकर्तरि अतः सुडागमः भवति प्र उपसर्गात् पूर्वकात् अत्र धातोः सुडागमः भवति टित्वात् आद्यवयत्वेन आगत्य तिष्ठति एवं खलु व्याख्याता कथयति अग्रे अन्यं विशेषं कथयन्नस्ति तर्हि कथं रूपाणि प्रास्तुम्पति नैव प्रस्तुम्पति प्रस्तुम्पतः प्रस्तुम्पन्ति प्रस्तुम्पसि प्रस्तुम्पतः प्रस्तुम्पतः प्रस्तुम्पामि प्रस्तुम्पावः प्रस्तुम्पामः एवं रूपाणि भविष्यन्ति एवमेव तदेव लुडादिषु अपि तत्र लिडादिष्वपि एवं खलु तत्र तदेव सुडागमः सर्वत्र भविष्यति पूर्वदेव रूपाणि भविष्यन्ति सुड् विशेषः वर्तते अग्रे कथयति व्याख्याता किं कथयति पश्यन्तु सुड् विधौ अस्मिन् तुम्पतौ इति स्थिपानिर्देशस्य प्रयोजनमाह स्थिपानिर्देशाद्यङ्लुकिन स्थिपाशपानुबन्धेन इत्युक्तेरिति भावः एवं खलु पूर्वं पठितं खलु मूले आदौ पठन्तु स्थिपानिर्देशा यङ्लुकिन प्रतोतुम्पीति एवं खलु यङ्लुगन्तः प्रयोगः अस्ति कः तोतुम्पीति अग्रे पठिष्यते अस्माभिः अतः पूर्वं पठितं खलु अस्माभिः किं स्थिपाशपानुबन्धेन एकाच उपदेशेन उदात्तात् इत्यत्र एकाच ग्रहणेन अयं नियमः ज्ञापितः खलु कः स्थिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च अग्रे कथमासीत् स्थिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च यत्रैकाचग्रहणं पञ्चैतानि न यङ्लुकि अतः स्थिपानिर्दिष्टः अयं सुट् इति कृत्वा यङ्लुकि अपि न भवति अतः यङ्लुक् प्रकरणे अत्र किञ्चित् अवधानं कर्तव्यं सुडागमः न कर्तव्यः इति भावः सम्यक् इति विशेषः अग्रे मूले कः धातुः वर्तते तृम्प एतदनन्तरं नैव तुम्प एतदनन्तरं तृप् इति धातुः वर्तते तस्य एकं रूपं प्रदत्तं वर्तते त्रोपति कथं रूपाणि लडादिषु सर्वाणि रूपाणि वदामः
त्रोपति त्रोपतः त्रोपन्ति त्रोपसि त्रोपतः त्रोपथः त्रोपामि त्रोपावः त्रोपामः लिट् तुत्रोप तुत्रोप तुत्रुपतुः तुत्रुपुः तुत्रोपितः तुत्रुपथुः तुत्रुप तुत्रोप तुत्रुपिव तुत्रुपिम ततः लुट् त्रोपिता त्रोपितारो त्रोपितारः त्रोपितासि त्रोपितास्ता त्रोपितास्ता त्रोपितास्मि त्रोपितास्वः त्रोपितास्मः लृट् त्रोपिष्यति त्रोपिष्यतः त्रोपिष्यन्ति त्रोपिष्यसि त्रोपिष्यतः त्रोपिष्यतः त्रोपिष्यामि त्रोपिष्यावः त्रोपिष्यामः लोट् त्रोपतु त्रोपता त्रोपतां त्रोपन्तु त्रोपत्रोपता त्रोपतं त्रोपत त्रोपानि त्रोपाव त्रोपामः तदनन्तरं लङ् अत्रोपत् अत्रोपताम् अत्रोपन् अत्रोपः अत्रोपतम् अत्रोपत अत्रोपम् अत्रोपाव अत्रोपाम लिङ् त्रोपे त्रोपेतां त्रोपेयुः त्रोपेः त्रोपेतं त्रोपेत त्रोपेयं त्रोपेव त्रोपेम आशिर्लिङ् तृप्या तृप्यास्तां तृप्यासुः तृप्याः तृप्यासं तृप्यास तृप्यासं तृप्यास्व तृप्यास्म लुङ् अत्रोपीत् अत्रोपिष्टाम् अत्रोपिषुः अत्रोपीः अत्रोपिष्टम् अत्रोपिष्ट अत्रोपिषम् अत्रोपिष्व अत्रोपिष्म लृङ् अत्रोपिष्यत् अत्रोपिष्यताम् अत्रोपिष्यन् अत्रोपिष्यः अत्रोपिष्यतम् अत्रोपिष्यत अत्रोपिष्यम् अत्रोपिष्याव अत्रोपिष्याम ततः अग्रे भवति धातुः तृम्प इत्यस्ति खलु अतः अत्र लटि लटः एकं रूपं मूले प्रदत्तं वर्तते तृम्पति तस्य अन्यानि रूपाणि तृम्पति तृम्पतः तृम्पन्ति तृम्पसि तृम्पथः तृम्पथः तृम्पामि तृम्पावः तृम्पामः लिटि तुत्रुम्प तुत्रुम्पतुः तुत्रुम्पुः तुत्रुम्पिथ तुत्रुम्पथुः तुत्रुम्प तुत्रुम्प तुत्रुम्पिव तुत्रुम्पिम लोट् तृम्पिता तृम्पितारो तृम्पितारः तृम्पितासि तृम्पितास्थः तृम्पितास्थ तृम्पितास्मि तृम्पितास्वः तृम्पितास्मः लृट् तृम्पिष्यति तृम्पिष्यतः तृम्पिष्यन्ति तृम्पिष्यसि तृम्पिष्यतः तृम्पिष्यतः तृम्पिष्यामि तृम्पिष्यावः तृम्पिष्यामः लोट् तृम्पतु तृम्पता तृम्पतां तृम्पन्तु तृम्पतृम्पतात् तृम्पतं तृम्पत तृम्पं तृम्पानि तृम्पाव तृम्पाम लङ् अतृम्पत् अतृम्पताम् अतृम्पन् अतृम्पः अतृम्पदम् अतृम्पत अतृम्पम् अतृम्पाव अतृम्पाम विध्रिङ् तृम्पे तृम्पेतां तृम्पेयुः तृम्पेः तृम्पेतं तृम्पेत तृम्पेयं तृम्पेव तृम्पेम आशीर्लिङ्गे नकारलोपः स्मर्तव्यः केन अनितां हृदायाः इत्यनेन यतोहि किदाशिषि इत्यनेन या सोटः कित्वं वर्तते अतः निमित्तं लभ्यते अतः तृप्या तृप्यास्तां तृप्यासुः तृप्याः तृप्यास्तं तृप्यास तृप्यासं तृप्यासो तृप्यास्म ततः लुङ् अतृम्पीत् अतृम्पिष्टाम् अतृम्पिषो अतृम्पीः अतृम्पिष्टम् अतृम्पिष्ट अतृम्पिषम् अतृम्पिष्व अतृम्पिष्म लृङ् अतृम्पिष्यत् अतृम्पिष्यत् अतृम्पिष्यताम् अतृम्पिष्यन् अतृम्पिष्यः अतृम्पिष्यतम् अतृम्पिष्यत अतृम्पिष्यन् अतृम्पिष्याव अतृम्पिष्याम तदनन्तरम् अग्रे भवति धातुः तुफ इति मूले एवं खलु तुफ धातोः अयं हिंसार्थकः अस्य एकं रूपं प्रदत्तं वर्तते तोफति खलु तोफति तोफतः तोफन्ति तोफसि तोफथः तोफतः तोफामि तोफावः तोफामः लिटि तुतोफ तुतुफथुः नैव तुथु तुथु तुतोफ तुतुफतुः तुतुफुः तुतोपिथ तुतोपिथ तुतुफथुः तुतुफ तुतोफ तुतुफिव तुतुफिम लोट् नैव लुट् तोफिता तोफितारो तोफितारः तोफितासि तोफितास्थः तोफितास्थ तोफितास्मि तोफितास्वः तोफितास्मः लृट् तोफिष्यति तोफिष्यतः तोफिष्यन्ति तोफिष्यसि तोफिष्यथः तोफिष्यथः तोफिष्यामि तोफिष्यावः तोफिष्यामः लोट् तोफतां तोफतु तोफतात् तोफतां तोफन्तु तोफतात् तोफतं तोफत तोफानि तोफाव तोफाम लङ् अतोफत् अतोफताम् अतोफन् अतोफः अतोफतम् अतोफत अतोफम् अतोफाव अतोफाम लिङ् तोफेत् तोफेतां तोफेयुः तोफेः तोफेतं तोफेत तोफेयं तोफेव तोफेम आशिर्लिङ् तुभ्या तुभ्यास्तां तुभ्यासुः तुभ्याः तुभ्यास्तं तुभ्यास्त तुभ्यासं तुभ्यास्व तुभ्यास्म लुङ् अतोफीत् अतोफिष्टाम् अतोफिषुः अतोफीः अतोफिष्टम् अतोफिष्ट
अतोऽभिषम् अतोऽभिष्व अतोऽभिष्म लृङ् अतोऽभिष्यत् अतोऽभिष्यताम् अतोऽभिष्यन् अतोऽभिष्यः अतोऽभिष्यतम् अतोऽभिष्यत अतोऽभिष्यम् अतोऽभिष्याव अतोऽभिष्याम। सम्यक्। अग्रे तुम्फ धातुः भवति, तस्य एकं रूपं मूले प्रदत्तं वर्तते, तुम्फति इति। तुम्फति एवं खलु। तर्हि कथं रूपाणि? तुम्फति तुम्फतः तुम्फन्ति तुम्फसि तुम्फथः तुम्फथः तुम्फामि तुम्फावः तुम्फामः। लिट् तुतुम्फ तुतुम्फत्तुः तुतुम्फुः तुतुम्फिथ तुतुम्फथुः तुतुम्फ तुतुम्फ तुतुम्फिव तुतुम्फिम। ततः लुट् तुम्फिता तुम्फितारो तुम्फितारः तुम्फितासि तुम्फितास्थः तुम्फितास्थः तुम्फितास्मि तुम्फितास्वः तुम्फितास्मः। लृट् तुम्फिष्यति तुम्फिष्यतः तुम्फिष्यन्ति तुम्फिष्यसि तुम्फिष्यथः तुम्फिष्यथः तुम्फिष्यामि तुम्फिष्यावः तुम्फिष्यामः। लोट् तुम्फतु तुम्फतात् तुम्फतां तुम्फन्तु तुम्फतात् तुम्फतं तुम्फत तुम्फानि तुम्फाव तुम्फाम। लङ् अतुम्फत् अतुम्फताम् अतुम्फन् अतुम्फः अतुम्फतम् अतुम्फत अतुम्फम् अतुम्फाव अतुम्फाम। लिङ् तुम्फेत् तुम्फेतां तुम्फेयुः तुम्फेः तुम्फेतं तुम्फेत तुम्फेयं तुम्फेव तुम्फेम। आशीर्निङ् तुभ्यात् अत्रापि अनिदितामिति स्मर्तव्यं। तुभ्यात् तुभ्यास्तां तुभ्यासुः तुभ्यः तुभ्यास्तं तुभ्यास्ता तुभ्यासं तुभ्यास्व तुभ्यास्म। लुङ् अतुम्फीत् अतुम्फिष्टाम् अतुम्फिषुः अतुम्फीः अतुम्फिष्टम् अतुम्फिष्ट अतुम्फिषम् अतुम्फिष्व अतुम्फिष्म। लृङ् अतुम्फिष्यत् अतुम्फिष्यताम् अतुम्फिषन् अतुम्फिष्यः अतुम्फिष्यतम् अतुम्फिष्यत अतुम्फिष्यम् अतुम्फिष्याव अतुम्फिष्याम। अग्रे वर्तते मूले धातुः त्रुफ एवं खलु। तस्य एकं रूपं प्रदत्तं वर्तते, त्रोफति इति। तत्र रूपाणि कथं? त्रोफति त्रोफतः त्रोफन्ति लघुवतुगुणः भविष्यति। त्रोफसि त्रोफत् त्रोफथः त्रोफथः त्रोफामि त्रोफावः त्रोफामः। तदनन्तरं लिट् तुत्रोफ तुत्रुफथुः तुत्रुफतुः तुत्रुफुः तुत्रोफिथ तुत्रुफथुः तुत्रुफ एवं खलु। तुत्रोफ तुत्रुफिव तुत्रुफिम। ततः लुट् त्रोफिता त्रोफितारो त्रोफितारः त्रोफितासि त्रोफितास्थः त्रोफितास्थ त्रोफितास्मि त्रोफितास्वः त्रोफितास्मः। लृट् त्रोफिष्यति त्रोफिष्यतः त्रोफिष्यन्ति त्रोफिष्यसि त्रोफिष्यथः त्रोफिष्यथः त्रोफिष्यामि त्रोफिष्यावः त्रोफिष्यामः। लोट् त्रोफतु त्रोफतात् त्रोफतां त्रोफन्तु त्रोफतात त्रोफतं त्रोफत त्रोफानि त्रोफाव त्रोफाम। लङ् अत्रोफत् अत्रोफताम् अत्रोफन् अत्रोफः अत्रोफतम् अत्रोफत अत्रोफम् अत्रोफाव अत्रोफाम। लिङ् त्रोफे त्रोफेतां त्रोफेयुः त्रोफेः त्रोफेतं त्रोफेत त्रोफेयं त्रोफेव त्रोफेम। आशीर्लिङ् त्रुभ्यात् त्रुभ्यास्तां त्रुभ्यासुः त्रुभ्यः त्रुभ्यास्तं त्रुभ्यास्ता त्रुभ्यासं त्रुभ्यास्व त्रुभ्यास्म। अग्रे लुङ् एवं तत्र आशीर्लिङि गुणः न भवति सम्यक्, यतोहि कितप्रकृतं भवति। अस्तु लुङि अत्रोभीत् अत्रोभिष्टाम् अत्रोभिषुः अत्रोभीः अत्रोभिष्टाम् अत्रोभिष्ट अत्रोभिषम् अत्रोभिष्व अत्रोभिष्म। लृङ् अत्रोभिष्यत् अत्रोभिष्यताम् अत्रोभिष्यन् बहुवचन अत्रोभिष्यः अत्रोभिष्यतम् अत्रोभिष्यत अत्रोभिष्यम् अत्रोभिष्याव अत्रोभिष्याम। सम्यक्। ततः अग्रे भवति मूले धातुः तृम्फ इति एवं खलु। हिंसार्थकेषु अन्तिमः एषु यः वर्तते तं पठामः। तस्य एकं रूपं मूले प्रदत्तं वर्तते, तृम्फति। अतः कथं रूपाणि? तृम्फति तृम्फतः तृम्फन्ति तृम्फसि तृम्फसथः त्रुम्फथः त्रुम्फामि त्रुम्फावः त्रुम्फामः। लिटि तुतृम्फ तुतृम्फतुः तुतृम्फुः तुतृम्फिथ तुतृम्फथुः तुतृम्फ तुतृम्फ तुतृम्फिव तुतृम्फिम। तदनन्तरं लुट् तृम्फिता तृम्फितारो तृम्फितारः तृम्फितासि तृम्फितास्थः तृम्फितास्थ तृम्फितास्मि तृम्फितास्वः तृम्फितास्मः। ततः लृट् तृम्फिष्यति तृम्फिष्यतः तृम्फिष्यन्ति तृम्फिष्यसि तृम्फिष्यथः तृम्फिष्यथः तृम्फिष्यामि तृम्फिष्यावः तृम्फिष्यामः। तदनन्तरं लोट्
तृम्भतु तृम्भतां तृम्भतु तृम्भतात तृम्भतां तृम्भन्तु तृम्भतात तृम्भतं तृम्भत तृम्भानि तृम्भाव तृम्भाम लङ् अतृम्भत् अतृम्भताम् अतृम्भन् अतृम्भः अतृम्भतम् अतृम्भत अतृम्भम् अतृम्भाव अतृम्भाम लिङ् तृम्भे तृम्भेतां तृम्भेयुः तृम्भे तृम्भेतं तृम्भेत तृम्भेयं तृम्भेव तृम्भेम आशीर्लिङ् तृभ्या तृभ्यास्तां तृभ्यासुः तृभ्याः तृभ्यास्तं तृभ्यास्त तृभ्यासं तृभ्यास्व तृभ्यास्म लुङ् अतृम्भीत् अतृम्भिष्णाम् अतृम्भिषुः अतृम्भीः अतृम्भिष्टम् अतृम्भिष्ट अतृम्भिषम् अतृम्भिष्व अतृम्भिष्म ततः लृङ् अतृम्भिष्यत् अतृम्भिष्यताम् अतृम्भिष्यन् अतृम्भिष्यः अतृम्भिष्यतम् अतृम्भिष्यत अतृम्भिष्यम् अतृम्भिष्याव अतृम्भिष्याम सम्यक् इति अस्ति कश्चन विशेषः येषु धातुषु इदानीं मूले किमुच्यते तत् पश्यामः किं कथयति इहाद्यौ द्वौ पञ्चमषष्ठौ च नीरेफाः नाम तेषु रेफः नास्ति निर्गतः रेफः येभ्यः अन्ये सरेफाः तेषु रेफः अस्ति तदस्माभिः तत्र तद् दृष्टमेव आद्याश्चत्वारः प्रथमान्ताः नाम तवर्गान्ताः तवर्गादयः ततो द्वितीयान्ताः नाम थवर्गान्ताः तथा आद्याश्चत्वारः एवं तथैव खलु दृष्टम् आद्याश्चत्वारः प्रथमान्ताः इत्युच्यते नाम पवर्गस्य पकारः अन्ते वर्तते तेषां ततो द्वितीयान्तः ततः अग्रे द्वितीयान्तः नाम फकारान्तः इति भावः अष्टौ अपि उकारवन्तः नाम अष्टसु अपि उकारः वर्तते तत्सर्वम् अस्माभिः दृष्टमेव सम्यक् इदानीम् अग्रे धातुः वर्तते धातुः न धातवः वर्तन्ते गत्यर्थकाः ते च के इति चेत् पर्प रफ रफि अर्ब पर्ब लर्ब बर्ब मर्ब कर्ब खर्ब गर्ब शर्ब शर्ब चर्ब गतौ इति एतेषां सर्वेषां रूपाणि वक्तव्यानि सन्ति अग्रे कथयति आद्यः प्रथमान्तः नाम पकारः अन्ते वर्तते अग्रे कथयति ततो द्वौ द्वितीयान्तौ नाम रफरफि फकारान्तौ इत्यर्थः ततः एकादश तृतीयान्तः प फ ब अर्थात् बकारान्तः द्वितीयतृतीयौ मुक्त्वा सर्वे रोपधाः नाम द्वितीयः रफ तृतीयः रफि एतान् विहाय अन्ये सर्वेपि प्रकृते रोपधाः वर्तन्ते सम्यक् अग्रे एकमेकं रूपं प्रदत्तं वर्तते तद् रूपं वयम् एकमेकं धातुं स्वीकुर्वन्तः अग्रे गच्छामः पर्पति इति कथयति मूले अस्ति खलु पर्प एवं खलु गत्यर्थकाः एते सर्वेपि अतः कथं रूपाणि पर्पति पर्पतः पर्पन्ति पर्पसि पर्पथः पर्पतः पर्पामि पर्पावः पर्पामः लिट् पपर्प पपर्पतुः पपर्पुः पपर्पिथ पपर्पथुः पपर्प पपर्पिव पपर्मिम पपर्पिम ततः लुट् पर्पिता पर्पितारु पर्पितारः पर्पितासि पर्पितास्थः पर्पितास्थः पर्पितास्मि पर्पितास्वः पर्पितास्मः ततः लृट् पर्पिष्यति पर्पिष्यतः पर्पिष्यन्ति पर्पिष्यसि पर्पिष्यतः पर्पिष्यतः पर्पिष्यामि पर्पिष्यावः पर्पिष्यामः ततः लोट् पर्पतु पर्पतां पर्पतां पर्पतु पर्पतात् पर्पतां पर्पन्तु पर्पतात् पर्पतं पर्पत पर्पानि पर्पाव पर्पाम ततः लङ् अपर्पत् अपर्पताम् अपर्पन् अपर्पः अपर्पतम् अपर्पत अपर्पम् अपर्पाव अपर्पाम लिङ् पर्पेत् पर्पेतां पर्पेयुः पर्पेः पर्पेतं पर्पेत पर्पेयं पर्पेव पर्पेम आशलिङ् पर्प्यात् पर्प्यास्तां पर्प्यासु पर्प्याः पर्प्यास्तं पर्प्यास्त पर्प्यासं पर्प्यास्व पर्प्यास्म लुङ् अपर्पीत् अपर्पिष्टाम् अपर्पिषुः अपर्पीः अपर्पिष्टम् अपर्पिष्ट अपर्पिषम् अपर्पिष्व अपर्पिष्म लृङ् अपर्पिष्यत् अपर्पिष्यताम् अपर्पिष्यन् अपर्पिष्यः अपर्पिष्यतम् अपर्पिष्यत अपर्पिष्यम् अपर्पिष्याव अपर्पिष्याम सम्यक् तदनन्तरम् अस्य एव लिटः एकं रूपं प्रदत्तं वर्तते पपर्प सम्यक् एवं तर्हि अद्य तावत् पर्प इति 12,400तमः धातुः एषः भवति एतावत् पर्यन्तमेव भवतु ततः रफ इति धातोः आरभ्य अग्रे वयं पठिष्यामः व्याख्यात्रा तु अग्रे शुभु शुम्भु इत्येतस्मिन् विषये उच्यमानं वर्तते तच्च अग्रिमे पाठे एव आगमिष्यति अनुपदमेव अद्यतनपाठः तावत् अत्रैव उपसंह्रियते
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च बुहादिप्रकरणस्यास्य अस्माकं क्रमे 92तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।